श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये युद्धोद्योगो नाम चतुर्विंशोऽध्यायः। ततः सम्मन्त्र्यानुमते कृष्णस्य स्वपुरोहितं द्रुपदः प्रेषयामास धृतराष्ट्राय शान्तये। स गत्वा धृतराष्ट्रं तं भीष्मद्रोणादिभिर्युतम् उवाच न विरोधस्त उत्पाद्यो धर्मसूनुना। यस्य भीमार्जुनौ योधौ नेता यस्य जनार्दनः श्रुतास्ते भीमनिहता जरासन्धादयोऽखिलाः। यथा च रुद्रवचनादवध्या राक्षसाधिपाः तीर्थविघ्नकराः सर्वे तीर्थान्याच्छाद्य संस्थिताः। तिस्रः कोट्यो महावीर्या भीमेनैव निषूदिताः भ्रातॄणां ब्राह्मणानां च लोकानां च हितैषिणा। ततो हि सर्वतीर्थानि गम्यान्यासन् नृणाङ्क्षितौ यथा जटासुरः पापः शर्वाणि वरसंश्रयात्। अवध्यो विप्ररूपेण वञ्चयन्नेव पाण्डवान् ज्ञात्वापि भीमसेनेन विप्ररूपस्य नो वधः। योग्य इत्यहतो भीमे मृगयार्थं गते क्वचित् यमौ युधिष्ठिरं कृष्णाञ्चादायैव पराद्रवत्। दृष्टो भीमेन तां त्यक्त्वा संसक्तस्तेन संगरे निपात्य भूमौ पादेन सञ्चूर्णितशिरास्तमः। जगाम किमुते पुत्राः शक्या हन्तुमिति स्मः निवातकवचाश्चैव हताः पार्थेन ते श्रुताः। जानासि च हरेर्वीर्यं यस्येदमखिलं वशे स ब्रह्मरुद्रशक्राद्यं चेतनाचेतनात्मकम्। तस्मादेतैः पालितस्य धर्मजस्य स्वकं वसु दीयतामिति तेनोक्तो धृतराष्ट्रो न चाकरोत्। ततः सहैव यदुभिः कृष्णं द्वारवतीं गतं युद्धसाहाय्यमिच्छन्तौ धार्तराष्ट्रधनञ्जयौ। युगपद्ययतुस्तत्र वेगेन जयदर्जुनम् दुर्योधनः शिरस्थान आसीनो भूद्धरेस्तदा। दर्पान्नाहं राजराज उपास्ये पादयोरिति तयोरागमनं पूर्वं ज्ञात्वैव हि हरिः प्रभुः। असुप्तः सुप्तवच्छिष्ये तत्रातिष्ठद्धनञ्जयः प्रणम्य पादयोः प्रह्वो भक्त्युद्रेकात् कृताञ्जलिः। तमैक्षत् प्रथमं देवो जानन्नपि सुयोधनं स्वागतं फल्गुनेत्युक्ते पूर्वमागामहन्त्विति। आह दुर्योधनस्तञ्च स्वागतेनाभ्यपूजयत् तयोरागमने हेतुं श्रुत्वा प्राह जनार्दनः। एकः पूर्वागतोऽत्रान्यः पूर्वदृष्टो मया यतः समं करिष्ये युवयोरेकत्राहन्निरायुधः। अन्यत्र 10,00,000 मे पुत्राः शूराः पदातयः इत्युक्ते फल्गुनः कृष्णं वव्रे तद्भक्तिमान् यतः। अन्यस्तत्रा भक्तिमत्वाद् वव्रे गोपान् प्रयुध्यतः पार्थानामेव साहाय्यं करिष्यन्नपि केशवः। तस्या भक्तिं दर्शयितुं चक्रे समवदीश्वरः। ततः पार्थेन सहितः पाण्डवान् केशवो ययौ। दुर्योधनो ययौ रामं सभयात् केशवस्य च न साहाय्यं करोमीति प्राह तत्स्नेहवानपि। उपप्लाव्ये सभायां हि तत्पक्षीयं वचो ब्रुवन् निराकृतः सात्यकिना समक्षं केशवस्य च। स च हार्दिक्यसंयुतः जगामहस्तिनपुरमक्षौहिण्यो दशाभवन्। एका च धार्तराष्ट्रस्य नानादेश्यैर्नृपैर्युताः सप्तपाण्डुसुतानां च मात्स्यद्रुपदकैकयैः।
धृष्टकेतुजरासन्धसुतकाशीनृपैर्युताः पुरुजित्कुन्तिभोजश्च चेकितानश्च सात्यकिः पाण्डवान् सेनया युक्ताः समीयुर्देवपक्षिणः विन्दानुविन्दावावन्त्यौ जयत्सेनोऽन्यकैकयाः क्षेमधूर्तिर्दण्डधरः कलिङ्गोऽम्बष्ठ एव च श्रुतायुरच्युतायुश्च बृहद्बलसुदक्षिणौ श्रुतायुधः सैन्धवश्च राक्षसोऽलम्बुसस्तथा अलायुधोऽलम्बलश्च दैत्या दुर्योधनं ययुः गत्वा दुर्योधनाहूतो भगदत्तोऽपि तं ययौ सपुत्रपौत्रो बाह्लीको भीष्मद्रोणकृपा अपि प्रीत्यर्थं धृतराष्ट्रस्य बभूवुस्तत्सुतानुगाः पाण्ड्यश्च वीरसेनाख्यः पाण्डवानेव संश्रितः शल्यं च पाण्डवानेव यान्तं ज्ञात्वा सुयोधनः सुसभाः कारयामास सर्वभोगसमन्विताः ता युधिष्ठिरकृप्ताः समत्वा शल्यो ब्रवीदिदम् य एताः कारयामास तदभीष्टं करोम्यहम् लीनः श्रुत्वा धार्तराष्ट्रः सत्यं कुर्वित्यभाषत देहि मे युद्धसाहाय्यमिति सोऽपि यशोऽर्थयन् रक्षार्थमात्मवाक्यस्य तथेत्येवाभ्यभाषत स पाण्डवांस्ततो गत्वा तैरनुज्ञात एव च तेजोवधार्थं कर्णस्य धनञ्जयकृतेऽर्थितः तथेत्युक्त्वा ययौ धर्मनन्दनं कौरवान् प्रति सञ्जयं प्रेषयामास धृतराष्ट्रोऽथ शान्तये पाण्डवान् प्रत्यधर्मं च युद्धं स प्रत्यपादयत् हठवादे वदद्भीमो यन्धर्मं द्रौपदी तथा तमेवोक्त्वा धर्मजस्तु चकार च निरुत्तरम् कृष्णोऽपि तस्य धर्मस्य प्रामाण्यं प्रत्यपादयत् ततो निरुत्तरः कृष्णं पाण्डवांश्च प्रणम्य सः निन्दितः सञ्जयेन सावाहूय विदुरन्निशि पप्रच्छसो वदद्धर्मं पार्थानां राज्यदापनम् ऐहिकस्य सुखस्यापि कारणं तदनिन्दितम् अन्यथा सर्वपुत्राणां नाशं धर्मातिलङ्घनम् तत्र भावमकृत्वा सज्ञानादिच्छन्नघक्षयम् विष्णोः स्वरूपं पप्रच्छसो स्मरच्च सनातनम् सा गत्या वदत्तत्त्वं विष्णोर्मायाविनः शुभा न गतिश्चेत्यथ प्रातः सञ्जयः पाण्डवोदितम् अवदद् धृतराष्ट्राय सभायां कुरु सन्निधौ राज्यन्नादात् पाण्डवानां ततो धर्मसुतो नृपः यदुक्तवान् सञ्जयाय यदिदित्सति नः पिता राज्यं तदा त्वमागच्छ विदुरो वा न चेन्न च तावथा नागतौ ज्ञात्वा मन्त्रयामास शौरिणा सोऽप्याहाहं गमिष्यामि सभायामृषिसन्निधौ वक्ष्ये पथ्यानि युक्तानि यदि नासौ ग्रहीष्यति वध्यः सर्वस्य लोकस्य स भवेत् सर्वधर्मः इत्युक्तो वैरमात्मोत्थं लोकमध्ये प्रहापयन् लोकसङ्ग्रहणार्थाय भीमसेनोऽब्रवीद्वचः नास्मन्निमित्तनाशः स्यात् कुलस्यापि वयं कुलम् रक्षितुं धार्तराष्ट्रस्य भवेमाधश्चरा इति इच्छताप्यखिलान् हन्तुं धार्तराष्ट्रान् दृढात्मना भीमेनोक्तो वासुदेवो लोकसङ्ग्रहणेच्छया वधन्तेषां धर्ममेव लोके ख्यापयितुं हरिः आक्षिपन्निव भीमन्तं युद्धाय प्रैरयद्दृढम् अभिप्रायं केशवस्य जानन् भीमो निजं बलम् राज्ञां मध्ये वदत्तच्च कृष्णोऽभ्यधिकमेव हि शशंस सत्यैः सद्वाक्यैराज्ञां मध्ये प्रकाशयन् वधं कुरूणां सद्धर्मं गुणान् भीमस्य चामितान्
नित्यमेकमनस्कौ तावपि केशवमारुती। एवं लोकस्य संवादहेतोः संवादमक्रताम्। ततः कृष्णोऽर्जुनं चैव कृपालुं सन्धिकामुकम् हेतुमद्भिः शुभैर्वाक्यैरनुनीय जगत्पतिः। उक्तो मानुषया बुद्ध्या नकुलेन सुनीतिवत् शौर्यप्रकाशनायैव युद्धं योजयताद्भवान्। इत्युक्तः सहदेवेन युयुधानेन चाच्युतः। दस्यूनान्निग्रहो धर्मः क्षत्रियाणां यतः परः। अतो न धार्तराष्ट्रैर्नः सन्धिः स्यादिति पार्षति। जगादकृष्णं सोऽप्येनामोमित्युक्त्वा विनिर्ययौ। ससात्यकिस्यन्दनवर्यसंस्थितः पृथा तनूजैरखिलैः स भूमिपैः। अन्वागतो दूरतरङ्गिरा तान् संस्थाप्य विप्रप्रवरैः कुरून्ययौ। एकोऽपि विष्णुः स तु भार्गवात्मा व्यासात्मकश्चानुगतो मुनीन्द्रैः। ययौ तदुक्तेर्हि गुणान् प्रवेत्तुन्नान्यो हि शक्तस्तमृते यतः प्रभुम्। स वन्द्यमानोऽखिलराष्ट्रवासिभिः प्रसूनवर्षैरभिवर्षितः सुरैः। संस्तूयमानः प्रणतोऽब्जजादिभिर्गजाह्वयं प्राप परो प्रमेयः। स भीष्ममुख्यैः सरसाभियातः सहैव तैः प्रययौ राजमार्गे। दिदृक्षवस्तं जगदेकसुन्दरं गुणार्णवं प्राययुरत्र सर्वे। सम्भावितस्तैः परमादरेण विवेशगेहं नृपतेरनन्तः। स भीष्ममुख्यान् पुरतो निधाय वैचित्रवीर्येण समर्चितोजः। रौक्मे निषण्णः परमासने प्रभुर्बभौ स्वभासा ककुभो वभासयन्। यथोचितं तेषु विधाय केशवो दौर्योधनं प्राप्य गृहं च पूजितः। पूजां तदीयां गुणवद्विडित्यसौ जग्राहनो विदुरं चाजगाम। स भीष्मपूर्वैरभियाचितोऽपि जगामनैषां गृहमादिदेवः। भक्त्याभिपूर्णेन ससम्भ्रमेण सम्पूजितः सर्वसमर्पणेन। परे दिनेऽसौ धृतराष्ट्रसूनुना समानीतः संसदि कौरवाणां। विवेशदिव्ये मणिकाञ्चनासने सार्धं मुनीन्द्रैः परमार्थवेदिभिः। सम्पूजितो भीष्ममुखैः समस्तैरराजराजीवसमाननेत्रः। यथोचितास्तत्र विधाय वार्ता जगादकाले कलिकल्मषापहः। वैचित्रवीर्यस्वकुलस्य वृद्ध्यै प्रदेहि राज्यं तव सत्सुताय। यशश्च धर्मं परमं प्रसादं मम त्वमाप्नोषि तदैव राजन्। अतोऽन्यथा यशसो धर्मतश्च हीनः प्रतीपत्वमुपैषि मेतः। इतीरितः प्राह ममातिवर्तिनं सुतं स्वयं मे प्रतिबोधयेति। स वासुदेवेन विबोधितोऽपि पापाभिसन्धिर्धृतराष्ट्रसूनुः। उत्थाय तस्मादनुजैरमात्यैर्नियन्तुमीशं कुमतिर्व्यधान्मतिम्। ये ये तदा केशवसंयमायन्यमन्त्रयंस्ते विबुधप्रतीपाः। अतो विकर्णप्रमुखा अपि स्म वध्यत्वमायन्न शुभां गतिं च। कर्णः सुरांशोऽपि सुयोधनार्थे न्यमन्त्रयद्भावतो नैव दुष्टः। अतो गतिश्चास्य सुशोभना भूद्यात्रानुकूलाः परमस्य ते शुभाः। ऋषिभिर्जामदग्न्येन व्यासेनाप्यमितौजसा। वासुदेवात्मकेनैवन्त्रिरूपेणैव विष्णुना। मातापितृभ्यां भीष्माद्यैरनुशिष्टोऽपि दुर्मतिः। दुर्योधनो मन्त्रयते मुकुन्दस्यानुबन्धनम्। अभ्येत्य केशवं प्राह दुर्योधनविनिश्चयम्। जानन्नप्यखिलं कृष्णस्तच्छ्रुत्वा सात्यकेर्मुखात्। वैचित्रवीर्यमवदत् पश्य मामिति सर्वगम्। अथ तेनाहुते पुत्रे सामात्ये पुरुषोत्तमः। स्वरूपं दर्शयामास सर्वगं पूर्णषड्गुणम्। तत्कालसूर्यामितदीप्तिसर्वजगद्भरं शाश्वतमप्रमेयम्।
दृष्ट्वैव चक्षुंषि सुयोधनाद्यान्यमीलयन् दीधितिवारितानि पिधाय रूपं पुनरेव तद्धरिर्वैचित्रवीर्येण समर्थितः पुनः कृत्वान्धमेव प्रययौ सुयोधनं सहानुकम्पापतमं प्रकाश्य अनन्तशक्तिः पुरुषोत्तमोऽसौ शक्तोऽपि दुर्योधनचित्तनिग्रहे नैव व्यधादेन मथोक्तकारिणन्निपातयन्नन्धतमस्यनन्तः पुनश्च कुन्ती गृहमेत्य कृष्णस्तथोद्योगं धर्मसुतस्य शिष्टम् श्रुत्वा ययौ सूर्यजमात्मयाने निधाय तस्यावददात्मजन्म आयाहि पार्थानिति तद्वचः स नैवाकरोन्मानितो धार्तराष्ट्रैः संस्थाप्य तं भगवान् द्रौणये च रहो वदन्मित्रभावं पृथाजैः यावत्पितुर्मरणं सोऽपि मैत्रीं वव्रे पार्थैस्तञ्च विसृज्य कृष्णः ययौ कुरून् पूर्वमेवोद्विसृज्य पृथा सुतानां ससकाशमीशः सम्प्रार्थितः पृथया चैव कर्णः पार्थैर्योगं याहि सूनुर्ममासि तेनाप्युक्ता वासविना विनाहं हन्यां सुतांस्ते न कथञ्चनेति ततो ययुः कौरवाः पाण्डवाश्च कुरुक्षेत्रं योद्धुकामाः सकृष्णाः चक्रुश्च ते शिबिराण्यत्र सर्वे शुभे देशे पाण्डवाः कृष्णबुद्ध्या इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये युद्धोद्योगो नाम चतुर्विंशोऽध्यायः। श्रीमध्वेषार्पणमस्तु।